च नमस्ताम्राय चारुणाय च नमः शङ्काय च पशुपतये च नम उग्राय च भीमाय च नमो अग्रे वधाय च धूरे वधाय च नमो हन्त्रे च हनीयसे च नमो वृक्षेभ्यो हरिकेशेभ्यो नमस्ताराय नमः शम्भवे च मयोभवे च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवधराय च वीगलज्जल प्रवाह पावितस्तरे घलेवलम्ब्य लम्बिताम्बुजङ्गमालिकां ढमड्ढमड्ढमन्निनादमड्ढमर्वयुच्चकार चण्डताण्डवं तनोतु न शिव शिवम् जय हो शंकरा आदिदेव शंकरा तेरे जाप के बिना चले ये सांस